सर्वावस्थांगतोऽपि वा यस्मरेत् पुण्डरीकाक्षं सभाख्याय नमः। शोभामानं महीयते संवत्सरं दीर्घायुः। हस्तो प्रक्षाल्य आचम्य ओम आचम्य ओम अच्युताय नमः, ओम अनंताय नमः, ओम गोविंदाय नमः। हस्तौ च प्रक्षाल्य आचम्याच्युताय नमः, ओम अनंताय नमः, ओम गोविंदाय नमः, ओम अनंताय नमः, ओम गोविंदाय नमः, ओम नारायणाय नमः, ओम माधवाय नमः, ओम गोविंदाय नमः, ओम विष्णवे नमः, ओम मधुसूदनाय नमः, ओम त्रिविक्रमाय नमः। भूतपिशाचाः एते भूमिभारकाः एते जामविरोधेन ब्रह्मकर्म समारभेत्। शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्य धृतवक्त्राद्याः पारिषद्याः परश्वतं तमाश्रये। ओं तपः भोगं सत्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। मा भोज्योतिरसोऽमृतं ब्रह्म भूर्भुवस्सुवरो। शुभे शोभने मंगले मुहूर्ते पृथिव्यां जम्बूद्वीपे भरतखण्डे च काब्दे मेरोर्दक्षिणदिग्भागे श्रीरङ्गस्य उत्तरदिक्प्रदेशे कृष्णागोदावर्योर्मध्यदेशे व्यवहारिकचान्द्रमाणेन प्रभवा ज्येष्ठ्यं वत्सराणां मध्ये स्वस्ति श्री शुभकृत्नाम संवत्सरे उत्तरादिने शिशिरऋतो माघमास शुक्लपक्षे शुभवासरे शुभनक्षत्रे शुभयोगे शुभकरण शुभ ఎంటర్టైన్మెంట్ ప్రథమ చలనచిత్ర ప్రారంభోత్సవ సమయే భక్తస్య గోత్రోద్భవస్య చెరుకూరి గరిబెళ్ళ గోత్రోద్భవస్య చెరుకూరి వెంకటమోహన్ ప్రసాద్ నామధేయస్య ధర్మపత్ని శ్రీదేవి నామధేయాయాః సకుటుంబానాం చ క్షేమాయురారోగ్యైశ్వర్యాణాం అభివృద్ధ్యర్థం మెడిపార గోత్రోద్భవస్య విజయేంద్ర రెడ్డి నామధేయస్య ధర్మపత్ని దీప్తి నామ్యాః సకుటుంబానాం చ కేఎస్ మూర్తి నామః సకుటుంబానాం చ వెన్నగంటి గోత్రోద్భవస్య యమురాజ శౌర్య సింహ నామధేయస్య సకుటుంబానాం చ క్షేమస్థైర్య ఐశ్వర్యాభివృద్ధ్యర్థం సంకల్పిత నూతన చలనచిత్ర ప్రారంభోత్సవ సమయే మహాగణాధిపతి సర్వదేవతా పూజాం కారయిష్యే. నిర్విఘ్నేన సమాప్యర్థం కలశ ఆరాధనం చ కరిష్యే. ఓం కలశస్య ముఖే విష్ణు కంఠే समाश्रितः मूले तत्र स्थितो ब्रह्मा मध्ये मातृगणा स्मृताः कुक्षौ सागराः सर्वे सप्तद्वीपा वसुन्धराः ऋग्वेदो यजुर्वेदः सामवेदोऽप्यधर्वणः अङ्गै च हिताः सर्वे कलशाम्बु समाश्रिताः अभ्यर्चयेत्। सर्वं विश्वाभूतान्यापप्राणावापपजवापो नमापोऽमृतमापः सम्राडापो विराडापस्वराडापच्छन्दागुष्यापो ज्योतिगुष्यापो यधोगुष्याप सर्वा देवता भूर्भुवस्सुवराप ॐ गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु द्रव्याणि सम्प्रोक्ष्य
उद्दीप्य स्वजातवेदो भद्रन्नरजं मम पशोगस्समख्यमावहरीवनं च दिशो दिशा हिंसीज्जातवेदो कामस्वं पुरुषं जगत् अभिप्रदग्नागैः श्रियामा परिपाधया ओ परमं पदकं सदा पश्यन्ति सूरयः दिवीवदिक्षुरादनौ प्रासोऽभिमन्यवो जागृवान् तस्मिन्धते विष्णोर्यः परमं पदम् स्वजातवेदो भद्रन्निर्जं मम वशोगश्चमह्यमावहदीवनं च दिशो दिशा पुरुषं जगतो अभिप्रदज्ञागहि श्रियामा परिपादया तद्विष्णोः परमं पदगुं सदा पश्यन्ति सूरयः दिवेव चक्षुरादतं तद्विप्रासो विपन्यवो जागृवान् सस्यमिन्धते विष्णोर्यः परमं पदम् ओम उद्दीप्य स्वजातवेदो भद्रन्निर्जं मम पशोगश्चमह्यमावहजीवनं च दिशो दिशा मानो हि हिंसेज्जातवेदो कामस्वं पुरुषं जगत् अभिप्रदज्ञागहि श्रियामा परिपादया गणपति हवामहे कविं कवीनामुपमश्रवस्तमो ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोतिभिस्सीदसादनौ पतये नमः मादनं समर्पयामि मादनं समर्पयामि महागणाधिपतये नमः वाद्यों समर्पयामि मुखे आचमनीं समर्पयामि समयामि मयोपवस्सान ऊर्जे दधातना महेरणाय दक्षते योगशिवतमोर्हस्तस्य भारतेनः उषतीरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय द्रमधः जनयधा जनः समेत पश्यता सौभाग्यमस्यै दत्त्वा याताः स्वं विपरेतना नित्यपुष्टाङ्गरीषणे सर्वभूतानां दामिहो बह्वये श्रियो ओम एकदन्ताय नमः ओम कपिलाय नमः ओम गजकर्णिकाय नमः ओम लंबोदराय नमः ओम विकटाय नमः ओम विघ्नराजाय नमः ओम धूमकेतवे नमः ओम गणाध्यक्षाय नमः ओम भालचन्द्राय नमः ओम गजाननाय नमः ओम वक्रतुण्डाय नमः ओम शूर्पकर्णाय नमः ओम हेरम्बाय नमः ओम स्कन्दपूर्वजाय नमः महागणाधिपतये नमः समर्पयामि भवेद्दिव्येनानागन्धैः सुगन्धितः आग्रे सर्वदेवानां धूपोऽयं प्रतिगृह्यता ईप्यस्वजातवेदो भद्रन्निर्जं मम पशोगश्चमह्यमावहदीवनं च दिशो दिशा स्वाहा अपानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा मध्ये मध्ये पाणीं समर्पयामि उत्तराभोजनं समर्पयामि हस्तौ प्रक्षालयामि पादौ प्रक्षालयामि ताम्बूलं समर्पयामि श्रुधि हवमध्याजमुदया त्वामवस्युराचके ब्रह्मणा वन्दमानस्तदासास्ते यजमानो हविर्भिः अयजमानो वरुणेह बोध्यर्जगं समानायुः प्रमोधि पुण्डरीकाक्षाय नमः आवाहयामि स्थापयामि पूजयामि वीर्याणि प्रवोचम्यः पार्थिवानि ममेरजागो सजो अस्कभाजदुत्तरगो ततस्थं विचक्रमाणस्त्रेधो
विष्णोरराडमसि विष्णो पृष्ठमसि विष्णो श्यत्रे विष्णो स्योरसि विष्णो ध्रुवमसि वैष्णवमसि विष्णवे त्वा ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेश नमो देवो न भूतो न भविष्यति स्थापयामि पूजयामि लक्ष्मीं क्षीरसमुद्रराडतनयां श्रीरङ्गदामेश्वरीं दासीभूतनमस्तदेव वनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभवद्ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सनिहितां वन्दे मुकुन्दप्रियां स्थापयामि पूजयामि वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युर्नमाम्यहम् विद्महे तीक्ष्णगुष्टाय धीमहि तन्नो नरसिंहः प्रचोदयात् आवाहयामि स्थापयामि पूजयामि अभिमुखीकरो मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मनं वानरयोधमुख्यं श्रीरामदूतं शिरसा नमामि सलिलं सलीलं विश्वोकवक्त्रं जनकात्मजायाः आदाय तेनैव ददाहलङ्कां नमामि तं प्राञ्जलिराञ्जनेयम् अवाहयामि स्थापयामि पूजयामि पुरुषः सहस्राक्षः सहस्रपाद स भूमिं विश्वतो वृत्वा अत्यधिष्ठद्दधाङ्गुलं पुरुषः एवेदगोधर्मो यद्भूतं यच्च भव्यो उदामृतत्वस्येदानः यदन्नेन तिरोहते एदावानस्य महिमा अदोज्यायागुस्वपूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवे त्रिपादोर्ध्वौ दैत्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं व्यक्रामद शासनानधने अभि तस्मात् विराडजायत विराजो अधिपूरुषः स जातो अत्यरिच्यत पश्चात् भूमिमधो पुरः यत्पुरुषेण हविषा देवा यज्ञमदन्वत वसन्तो अस्यासीदाज्यो ग्रीष्मयुत्मशरर्थभिः सप्तास्यादन्वरिधयः त्रिसप्तसमिधः कृताः देवा यज्ञं तन्वानाः अबद्धं पुरुषं पदो तो यज्ञं परिः प्रोक्षन् पुरुषं जातमकृतः तेन देवा अयुजन्त साध्यार्हे स्वये तस्मात् यज्ञात् सर्वहुतः सम्भृतं बृहदाज्यं पयोगस्तागुश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्रये तस्मात् यज्ञात् सर्वहुतः रुजः सामानि जग्निरे छन्दागुंसुजग्निरे तस्मात् यदस्तस्मात् जायत तस्मादश्वा अजायन्त एकेजो भयादतः गावो हजग्निरे तस्मात् जाता अजावयः यत्पुरुषं व्यदधुः कथिता व्यकल्पयन् मुखं किमस्य कौ बाहु गावो रूपादावुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरोदरस्येद्वैश्यः पद्भ्यागुंशोद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुर्जायत ओम नारायणाय नमः ओम माधवाय नमः ओम गोविन्दाय नमः ओम विष्णवे नमः ओम मधुसूदनाय नमः ओम त्रिविक्रमाय नमः ओम वामनाय नमः ओम श्रीधराय नमः ओम ऋषिकेशाय नमः ओम पद्मनाभाय नमः ओम दामोदराय नमः ओम संकर्षणाय नमः ओम वासुदेवाय नमः ओम प्रद्युम्नाय नमः ओम अनिरुद्धाय नमः ओम पुरुषोत्तमाय नमः ओम अधोक्षजाय नमः ओम नारसिंहाय नमः ओम अच्युताय नमः ओम जनार्दनाय नमः ओम उपेन्द्राय नमः ओम हरये नमः ओम श्रीकृष्णाय नमः ओम श्रीवेंकटेशाय नमः ओम शेषाद्रिनिलयाय नमः ओम चतुर्गोचराय नमः ओम विष्णवे नमः ओम सदञ्जनगिरीशाय नमः ओम ऋषाद्रिपतये नमः श्रीनिवास परब्रह्म ब्रह्मणे नमः पत्रपुष्पाणि समर्पयामि महालक्ष्मी अस्तु करिष्ये
प्रकृत्यै नमः ॐ विकृत्यै नमः ॐ विद्यायै नमः ॐ सर्वभूतहितप्रदायै नमः ॐ सिद्धायै नमः ॐ विभूत्यै नमः ॐ सुरभ्यै नमः ॐ परमात्मिकायै नमः ॐ वाचे नमः ॐ पद्मालयायै नमः ॐ पद्मायै नमः ॐ सुजये नमः ॐ स्वाहायै नमः सुधायै नमः ॐ धन्यायै नमः ॐ हिरण्मयै नमः ॐ लक्ष्म्यै नमः ॐ नित्यपुष्टायै नमः ॐ विभावर्यै नमः आदित्यै नमः ॐ दित्यै नमः ॐ दीप्तायै नमः ॐ वसुधायै नमः ॐ वसुधारिण्यै नमः ॐ कमलायै नमः ॐ कान्तायै नमः ॐ क्षमायै नमः ॐ क्षीरोदसम्भवायै नमः ॐ अनुग्रहपरायै नमः ॐ बुद्धये नमः ॐ अनघायै नमः ॐ हरिवल्लभायै ॐ अशोकायै नमः ॐ अमृतायै नमः ॐ दीप्तायै नमः ॐ लोकशोकविनाशिन्यै नमः ॐ धर्मनिलयायै नमः ॐ करुणायै नमः ॐ लोकमात्रे नमः ॐ पद्मप्रिय ॐ पद्महस्तायै नमः ॐ पद्माक्षै नमः ॐ पद्मसुन्दर्यै नमः ॐ पद्मोद्भवायै नमः ॐ पद्ममुख्यै नमः ॐ पद्मनाभप्रियायै नमः ॐ रमायै नमः ॐ पद्ममालाधरायै नमः ॐ देव्यै नमः ॐ पद्मिन्यै नमः ॐ पद्मगन्धिन्यै नमः ॐ पुण्यगन्धायै नमः ॐ सुप्रसन्नायै नमः ॐ प्रसादाभिमुख्यै नमः ॐ प्रभायै नमः ॐ चन्द्रवदनायै नमः चन्द्रायै नमः ॐ चन्द्रसहोदर्यै नमः ॐ चतुर्भुजायै नमः ॐ चन्द्ररूपायै नमः ॐ इन्द्रायै नमः ॐ इन्दुशीतलायै नमः ॐ आक्लादजनन्यै नमः ॐ पुष्यै नमः ॐ शिवायै नमः ॐ शिवगर्यै नमः ॐ सत्यै नमः ॐ विमलायै नमः ॐ विश्वजनन्यै नमः ॐ तुष्टये नमः ॐ दारिद्र्यनाशिन्यै नमः ॐ प्रीतिपुष्करिण्यै नमः ॐ शान्तायै नमः ॐ शुक्लमाल्याम्बरायै नमः ॐ श्रियै नमः ॐ भास्कर्यै नमः ॐ बिल्वदलयायै ॐ वरारोहायै नमः ॐ यशस्विन्यै नमः ॐ वसुन्धरायै नमः ॐ उदाराङ्गायै नमः ॐ हरिण्यै नमः ॐ हेममालिन्यै नमः ॐ धनधान्यकर्यै नमः ॐ सिद्धये नमः ॐ श्रेणसौम्यायै नमः ॐ शुभप्रदायै नमः ॐ रूपवेशमगदानन्दायै नमः ॐ वरलक्ष्म्यै नमः ॐ वसुप्रदायै नमः ॐ शुभायै नमः ॐ हिरण्यप्राकाराय सुततनयायै नमः ॐ जयायै नमः ॐ मङ्गलदेव्यै नमः ॐ विष्णुवक्षस्थल विष्णुपत्न्यै नमः ॐ सन्नाक्ष्यै नमः ॐ नारायणसमाश्रितायै नमः ॐ दारिद्र्यध्वंसिन्यै नमः ॐ देव्यै नमः ॐ सर्वोपद्रववारिण्यै नमः ॐ नवदुर्गायै नमः ॐ महाकाल्यै नमः ॐ ब्रह्मविष्णुशिवात्मिकायै नमः सम्पन्नायै नमः ॐ भुवनेश्वर्यै नमः ॐ श्रीमहालक्ष्मी नमः प्रार्थ्यत प्रियमेधादो अर्चत अर्चन्तु पुत्रका उदपुरन्न दुष्वर्चत अर्चत प्रार्थ्यत पुण्डरीकाक्ष पुण्डरीकाक्ष पुण्डरीकाक्षाय नमः ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेशमो देवो न भूतो न भविष्यति आवाहयामि स्थापयामि पूजयामि धूपमाग्रापयामि भवेत् दिव्ये नानाग्रन्थैः सुसंवितः आग्नेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम् धूर्वधूर्वन्तं धूर्वतयोऽस्मान् धूर्वधितं धूर्वयं वयं धूर्वामस्मिन् देवानामसि प्रियमेधादो अर्चत अर्चन्तु पुत्रका उदपुरन्न दुष्वर्चत अर्चत प्रार्थ्यत ॐ स्वजातवेदो भग्ननिर्वृतिं मम पशोगस्रमह्यमावह जीवनं च दिशो दिशा ॐ मानो हि गुंसेत् जातवेदो गामश्वं पुरुषं जगत् अभिप्रदज्ञागहि श्रियामा परिपादय ॐ तत्विष्णो परमं पदगुं सदा पश्यन्ति सूरयः दिवेव चक्षुरादधं तत्विप्रासो विपन्यवो जागृवान् सस्मिन्धते विष्णोर्यः परमं पदम् ॐ रं जगज्योतिरूपाय नमः समर्पयामि धूपमाग्रापयामि दीपं सन्दर्शयामि प्रार्थ्यत प्रियमेधादो अर्चत अर्चन्तु पुत्रका उदपुरन्न दुष्वर्चत अर्चत प्रार्थ्यत
तीर्थानि स्वाहा अपानाय स्वाहा व्यानाय स्वाहा ॐ उदानाय स्वाहा ॐ समानाय स्वाहा ॐ ब्रह्मणे नमः मध्ये मध्ये पानीयं समर्पयामि उत्तराभूद्रं समर्पयामि हस्तौ प्रक्षालयामि पादौ प्रक्षालयामि ताम्बूलं समर्पयामि कर्पूरमङ्गलनीराजनदीपं सन्दर्शयामि ब्रह्मदो पूर्णं दधाति मधुव्योसानीति एकदा ब्रह्मणमुपहरति एकदैव इदमान आयुस्तेजो दधाति कल्याणनिधने निधनेऽर्थिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् तनयां श्रीरङ्गधामेश्वरीं दासीभूतनमस्तदेव वनितान् लोकैकदीपाङ्कुराम् श्रीमन्मन्दकटाक्षलब्धविभव ब्रह्मेन्द्र गङ्गाधरा त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियाम् जम्भोज्यो स्वराज्यं वैराज्यं पालमेष्ट्यो राज्यो महाराज्यमाधिपत्यमयं पर्यायीशा सार्वभौमः सर्वायुषः आन्धातात्परार्थात् यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ते प्रदक्षिणवदे पदे पापोऽहं पापकर्माणां पापात्मा पापसम्भवः त्राहि मां कृपया देव शरणागतवत्सला अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष जनार्दना समर्पयामि मयजन्त देवास्तानि धर्माणि प्रथमान्यासन् ते हनागं महिमानः सृजन्ते साध्याः सन्ति देवाः शोभनार्थे क्षेमाय पुनरागमनाय च రెడీ ఇగో బాబు ఇట్రా द्योर्वरिणान्तरिक्षं महित्वा उपस्थेते देव्यदितेऽन्यमन्नादमन्नाद्यायादधे आयङ्गौः पृश्निरक्रमेत सदन्मातरं पुनः पितरं च प्रयन्सुवः त्रिगुंशद्धामविराजति वाक्पतङ्गाय श्रिये प्रत्यस्य वहद्युभिः अस्य प्राणादपानद्यन्तश्चरति रोचना व्यक्षन्महिषः सुवः यत्वा क्रुद्धः परो वपमन्यो नायदवर्त्या सुकल्पमग्ने तत्तव पुनस्त्वोद्दीपयामसि युक्ते मन्युपरो तस्य पृथिवी मनुदध्वसे आदित्या विश्वे तद्देवा वसवश्च समाभरन् मेदिनी देवी वसुन्धरा स्यात् वसुधा देवी वासवी ब्रह्मवर्चसपितॄणां श्रोत्रं चक्षुर्मनः देवी हिरण्यगर्भिणी देवी प्रसोवरी सदने सत्यायने सीता समुद्रवती सावित्री मनो देवी मह्यङ्गी महोधरणे महोद्यतिष्ठते शृंगे शृंगे यज्ञे यज्ञे विभीषणे इंद्रवत्नी व्यापिनी धरसिज इह
वायुमती जलशयनी श्रियं धाराजा सत्यन्तो परिमेदिनी सोपरिधत्तङ्गाय विष्णुपत्नीं महीं देवीं माधवीं माधवप्रिया लक्ष्मीं प्रियसखीं देवीं नमाम्यच्युतवल्लभा ॐ या फलिनीर्या अफला पुष्पायाश्च पुष्पिणीः बृहस्पतिप्रदोधास्तानो मुञ्जन्त्वगुंहसः तद्विष्णोः परमं पदगुं तदा पश्यन्ति सूरयः दिवीव चक्षुराददो तद्विप्रासो विपन्यवो जागृवां सस्यमिन्धते विष्णोर्यः परमं पदम् ॐ हिरण्यवर्णां हरिणीं सुवर्णरयदस्वजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तामावह जातवेदो लक्ष्मीमनपगामिनी यस्यां हिरण्यं विन्देयङ्गामश्वं पुरुषानः अश्वपूर्वान् रथमद्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपक्वये श्रीर्मा देवी जुहताम् कांसोऽस्मितां हिरण्यप्राकारां कारामार्त्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपक्वये क्वये श्रियो मनसः काममागोतिं वाजः सत्यमशीमहे पशूनां रूपमन्यस्य मयि श्रीयदां यशः कर्दमेन प्रजाभूतं ध्रुवन्ते राजा वरुणो ध्रुवं देवो बृहस्पतिः ध्रुवन्त इन्द्रस्याग्निश्च राष्ट्रो धारयतां ध्रुवम् ध्रुवं ध्रुवेण हविषा कस्मै देवाय ब्रुवन् अयं च ब्रह्मणस्पतिः सुमुहूर्तोऽस्तु मुहूर्तकाले सूर्यादीनां नवानां ग्रहाणाम् अनुकूल्यता फलसिद्धिरस्तु तथास्तु
మేడం రా మేడం ఓకే సార్ రామా మేడం మున్నా మున్నా మీరు స్వామి